तुलसीहारधारणं स्वर्णाभूषणभूषितं कृष्णकारुण्यभरितं पाण्डुरङ्गम् अहं भजे। शङ्खपद्मधरं दिव्यं मन्दस्मितमुखाम्बुजं पुण्डलीकेन बन्धं तं पाण्डुरङ्गम् अहं भजे। नारायणं महाबाहुं विश्वात्मानं परन्तपं ललाटे लिङ्गधरणं पाण्डुरङ्गम् अहं भजे। भक्तानां पालकं पूर्णं परमानन्दविग्रहं नादब्रह्ममयं सौम्यं पाण्डुरङ्गम् अहं भजे। रुक्मिणीं कृष्णभार्या च रङ्गनाथप्रियां शुभां देवीं विश्वात्मिकां कान्तां कमलां सततं भजे। क्षीरसागरकन्यां तां सर्वाभरणभूषितां मोक्षदात्रीं परां विद्यां कमलां सततं भजे। कनन्ताटङ्कभूषां च मातरं पद्ममालिनीं स्वर्णपात्रधरां दिव्यां कमलां सततं भजे। महाराज्ञी महादेवीं महालक्ष्मीं सुभाषिनी कमलाक्षी सुशान्तां च कमलां सततं भजे।